ॐ पवित्रेस्तो वैष्णव्यौ सवितुर्वप्रसूनामच्छिद्रेण पवित्रे सुश्रीभिः तस्य ते पवित्रपदे पवित्रभूतस्य यत्कामपुरे तच्छकीयम्। पृथिवी शान्तिरापः शान्तिरौषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि सुशान्तिर्भवतु। ॐ विश्वानि देव सवितर्दुरितानि परासुव जगपदरन्तन्नहासुव इमा रुद्राय तपसि कपर्दिने क्षयद्विराय प्रभरामहीमतिः। अजायत श्रोत्राद्वायुश्च प्राणश्च मुखाद्गनिरजायत नाभ्या आसीदन्तरिक्षगुं शीष्णोर्द्यौः समवर्तत पदभ्यां भूमिर्दिशः श्रोत्रा तथा लोकान्न कल्पयन् यत्पुरुषेण विखादि भाजग्यमतन्वत विशल्यो बाणमाङ्गुता। ॐ नमः पार्वती पतये हर हर।